ओम ह्रीं श्रीं ह्रीं क्रियालक्ष्मी नमः। ओम क्रियाशक्ति स्वरूप स्वां क्रियात्मकदर्शिनी क्रियामयी श्रियं देवी धनधान्यञ्जरेखिणी। ओम ह्रीं श्रीं ह्रीं क्रियालक्ष्मी नमः। ओम ज्ञानशक्ति स्वरूप स्वां ज्ञानज्योतिप्रदर्शिनी ज्ञानमार्गपरं देवी ज्ञानानन्दप्रदायिनी। ओम ह्रीं श्रीं ह्रीं विज्ञानलक्ष्मी नमः। ओम भोगशक्ति स्वरूप स्वां भोगभाग्यप्रदायिनी सिद्धिप्रदं देहि बुद्धिदायिनी। ओम ह्रीं श्रीं ह्रीं सिद्धिलक्ष्मी नमः। ओम धीरशक्ति स्वरूप स्वां धीरस्वरूपिणी तुष्टिपुष्टिप्रदे देहि इष्टसिद्धिप्रदायिनी। ओम ह्रीं श्रीं ह्रीं सूर्यलक्ष्मी नमः। ओम महाशक्ति स्वरूप स्वां महामहिमशालिनी महामहिमसम्पन्ने महालक्ष्मी नमोस्तुते। ओम ह्रीं श्रीं ह्रीं महालक्ष्मी नमः। ओम शांति शांति शांति। श्री सूक्त जपतां चंद्रं हिरण्मयीं लक्ष्मीं जातवेदो महावहः तामावहवेदो लक्ष्मी अनन्तगामिनी यस्यां हिरण्यपिण्डं भावस्वं पुरुषाणाम् अश्वपूर्वां व्रतमध्यामस्थिताः प्रबोधिनीं श्रेयन्ते देव बाह्वये श्रीकाः देवीं विजयां कामस्मितां हिरण्यप्राकारां ज्वलन्ते तृप्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां कामिनो बाह्वये श्रियं यशसां ज्वलन्ते प्रियलोके देवदुष्टामुदारां तां पद्मिनीं चरणमाप्रपद्ये स्वलक्ष्मीर्यस्य तां त्वां वृणे आदित्यवर्णे तपसो विजातो वनस्पतिः वृक्षोदबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायासनाय अलक्ष्मीम् उभयतुमार्देव सिद्धिश्चमदिनसः प्रातोर्भूतो विरामस्ते सिद्धिर्निवृत्तिं ददातु मे शुक्तिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्याम् अमूलिकसमृद्धिं च सर्वां निर्वृतमे गृहात् गन्धद्वारान्तुरादर्शां नित्यपुष्टां करिष्यति ईश्वरीयं सर्वभूतानां तामिनो बाह्वये श्रियं मनसङ्काममाकूतिं वाचः सत्यमशीमयि पशूनां रूपमन्यस्य मयि श्रीकलिताय विश्वनारायणकुमारीं विश्वमेवेदं पुरुषसद्विश्वमुपजीवति पठे विश्वशान्तेश्वरं शाश्वतं शिवमच्युतं नारायणमामेयं विश्वात्मानपरायणं नारायणपरो ज्योतिर्मनारायणं परः नारायणपरं ब्रह्मतत्त्वं नारायणं परः नारायणपरो ज्ञातं नारायणं परः यच्चकिञ्चित् सर्वं दृश्यते श्रूयते वा अन्तर्बहिः सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविं समुद्रेण विश्वशम्भुवं परमोत्तमप्रतीकाशकं हृदयं चाम्यलोकम् अधो निष्ठाविदस्याते रामः परितिष्ठते द्वाराहारभाति विश्वस्यायतनमार्गं सनतं शिलाविस्तुलं प्रत्यामोषसन्निवं तस्याहार्तिशुजलं सूक्ष्मं तस्मिन् सर्वं। ओम ह्रीं श्रीं ह्रीं शक्तिलक्ष्मी नमः। ओम मंत्रलक्ष्मी नमस्तुभ्यं महामन्त्रविलासिनी मंत्रं देहि परं देहि सिद्धं देहि सुरेश्वरी। ओम ह्रीं श्रीं ह्रीं मंत्रलक्ष्मी नमः।
सर्वदेहि सर्वकामांश्च देहि मे। ॐ ऐं श्रीं ह्रीं नित्यलक्ष्म्यै नमः। ॐ